पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णुः गुरुरेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्मान्यः व्यासश्री परिवारस्य महामान्याः सदस्याः संस्कृत मातुः योग्यतम दायादाः भारतस्य विभिन्न राष्ट्रेभ्यः समाहुताः समागताः उपस्थिताः विद्वांसः भगवत्याः शारदाम्बिकायाः साक्षात् आशीर्वादेन विद्युत्तल्लजानां च शुभाशिषा अयं व्यासश्री ज्ञानदीप कार्यक्रमः प्रायशः करोनाकालात् प्रारभ्य अद्यावधि अव्याहतगत्या एव प्रचलति। तत्र संस्कृतशास्त्रस्य प्रायशः प्रमुखानां विषयाणां चर्चा अस्माभिः कृता एव। भारतात् बहिः अपि ये तिष्ठन्ति विद्वांसः विदुष्यः अत्र आगत्य सर्वेव स्वकीयं भाषणामृतम् अस्मभ्यं प्रायच्छन्। अद्य अस्मिन् क्रमे अस्माभिः एव प्रार्थिताः सन्ति आचार्याः शोभा मिश्र महोदयः। भवन्तः जानन्ति संस्कृतसाहित्यस्य यदा पृष्ठायाः उन्मोचनं क्रियते तदा वरिष्ठाः सकलगुणकुशलाः ये विद्वांसः सन्ति तेषु अन्यतमः भवन्ति आचार्यः रेवाप्रसाद द्विवेदी महोदयः। आचार्य रेवाप्रसाद द्विवेदी महोदयः संस्कृतसाहित्यस्य भगीरथतुल्याः एव विद्वांसः। तेषां कन्या आचार्या शोभा मिश्र महोदया अद्य अस्माभिः एव सम्प्राप्ताः सन्ति। अस्माकं कार्यक्रमस्य न श्रूयते महोदय। हाँ, न श्रूयते। इदानीं श्रूयते वा? मां श्रूयते। अस्तु तर्हि अस्माभिः सम्प्रार्थिताः सन्ति आचार्याः शोभा मिश्र महोदयाः। ताः कानपुर मध्ये एकस्मिन् महाविद्यालये कार्यरताः सन्ति। एतस्मामेव ज्येष्ठभ्रातरः सदाशिव कुमार द्विवेदी महोदयाः तत्र बीएससी मध्ये इदानीमपि कार्यरताः सन्ति। वस्तु यद्वा भवतु नाम अस्माकं विलम्बो जातः, विलम्बेनापि कार्यसिद्धिर्भविष्यति नास्त्यत्र सन्देहस्य अवसरः। अहं सर्वानेव एकेनैव वाक्येन एकतन्त्रेण तत्र मञ्चं प्रति सर्वानेव स्वागतवाक्येन आह्वयामि। इदानीम् अस्माभिः संयुक्ताः सन्ति आचार्य विद्यासागर महोदय शृङ्गेरी परिसरः, आचार्याः प्रमोद चंद्र मिश्र महोदय पुरीतः, आचार्याः प्रशांत कुमार महला महोदय रायगंजतः, रविकृष्ण महोदय झारखंडतः, सुधा महोदय सन्ति, कार्तिक महोदय बंगालतः, अन्येपि बहवः विद्वांसः अस्माभिः एव संयुक्ताः सन्ति। चंदन महंती महोदय सुनेली देई महोदय गंगाधर विश्वविद्यालयतः, उपेन्द्र मैत्री महोदय मणिपुरतः,
अनेनैव प्रकारेण आचार्यार्थाः सम्मिलिताः सन्ति वयं सर्वे अद्यामः आचार्याः भारतीय ज्ञान परंपरायां चतुष्षष्टि कलासु आलेख्यम्। अस्तु, इदानीं मनोरञ्जन दुर्गाकरण महोदयाः एव वैदिकमङ्गलवाक्येन कार्यक्रमं चारयिष्यन्ति। तत्र आचार्य प्रमोदचन्द्र आचार्य दुर्गाकरण। श्री गुरुभ्यो नमः। हरि ओम। या ते धामानि परमाणि या वमाया मध्यमा विश्वकर्मन्नुदेमा सक्षा सखिभ्यो हविषस्वभावः स्वयं योजस्वतन्वं वृधानः वाचस्पतिं विश्वकर्माणमूर्तये मनोजुवं वाजे अद्याहुवेमा स नो विश्वानि हवनानि जोषद्विश्वशम्भूरवसे साधुकर्मा विश्वकर्मन् हविषा वावृधानः स्वयं योजस्व पृथिवीमुतद्याम् मह्यन्त्वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु विश्वकर्मन् हविषा वर्धनेन त्रातारमिन्द्रमकृणोरयुध्यम् तस्मै विषः समानमन्तपूर्वीरयमुग्रो विहव्यो यथा सत्। हरिः ओम्। धन्यवादाः दुर्गासन रथ महोदयाः। इदानीम् अहं सम्प्रार्थये आचार्यः प्रमोदचन्द्र मिश्रवर्याः एव श्लोकात्मकं स्वागतं व्याहरन्तु। आचार्यः प्रमोदचन्द्र मिश्र महोदय, श्री जगन्नाथ संस्कृत विश्वविद्यालयतः। चतुर्मुख मुखम्भोज वनहंस वधुर्मम मानसे राजतां नित्यं सर्वशुक्ला सरस्वती परम वन्दनीयाः अस्यैव कार्यक्रमस्य अध्यक्षपादाः आचार्यः हरे कृष्ण शतपथि महाभागाः उपस्थिताः समग्र भारतवर्षस्य सुविदिताः विद्वांसः अस्माकं परमं सौभाग्यं द्विवेदी महाभागानां सुकन्याः अस्माकं पुरतः शोभामिश्रा महाभागा जाः एव अद्य भारतीय ज्ञान परंपरायां चतुष्षष्टि कलासु आलेख्यम् इति विषये अस्मान् उद्बोधयिष्यन्ति। कार्यक्रमस्य प्रारम्भे अस्माकं अध्यक्षपादानाम् आचार्याणां हरे कृष्ण शतपथि महाभागानां वयं स्वागतं सुस्वागतं व्याहरामः। अस्माकम् अध्यक्षपादाः अनेकेषां विश्वविद्यालयानां कुलपतिचराः येषां कार्यशैली तु सर्वथा नवीना आसीत्। तदर्थं तेषां वाग्मितया सह कार्यधारामद्यापि प्रशंसन्ति विद्वांसः। तदर्थं तेषामेव स्वागतं सर्वादौ व्याहरामः। अपूर्वा सेमुषीजेषां कार्यशैली नवानिशं सहर्षं स्वागतं तेषां श्रीहरे कृष्ण धीमताम्। एवं भूतानां विश्वविख्यातानां वाग्मी प्रवराणां मार्गदर्शनेन कार्यक्रमोऽयं प्रचलति। अतः तेषां स्वागतं सुस्वागतं व्याहरामः। वयं पश्यामः आचार्या शोभामिश्रा महाभागा मुख्यालोचिका अस्याः सभायाः तासामेव स्वागतं वयं कुर्मः। रेवाप्रसाद द्विवेदी महाभागानां भाषणम् अस्माभिः बहुपूर्वं श्रुतं।
सम्प्रति तासां कन्यकानां कण्ठतः वयं चतुष्षष्टि कला विषयेषु अतः तासां स्वागतं व्याहरामः। शोभा मिश्रा सुविदुषी कला विद्या धुरन्धरा तस्याः सुस्वागतं कुर्वे व्यासपीठे बुधान्विते। एवं भूतानां विदुषीणां वयं स्वागतं कुर्मः। पुनश्च पश्यामो वयम् अस्य कार्यक्रमस्य मुख्यभूताः जे समन्वयनं कुर्वन्ति ते भवन्ति व्यासश्री महिमा वृद्धि यतन्ते दिवानिशं बुद्धेश्वर षडङ्गिनः। तेषामपि वयं स्वागतं कुर्मः। व्यासश्री महिमा वृद्धि जे यतन्ते दिवानिशं सस्नेहं स्वागतं तेषां बुद्धेश्वर षडङ्गिनाम्। पुनश्च वयं पश्यामः अयं यः कार्यक्रमः प्रचलति व्यासश्री कार्यक्रमः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य व्यासायनन्यासस्य पक्षतः शतज्ञानदीप व्याख्यानमालायाः सम्प्रति तृतीयं पुष्पं प्रस्फुटितं भवति। तस्य पुष्पघ्राणाय समग्र भारतवर्षस्य विद्वत्तल्लजाः अत्र केन्द्रीभूताः सन्ति। न केवलं एतत् अपितु अनेके गवेषकाः अनेके छात्राः छात्र्यश्च समवेताः सन्ति। सर्वेषाम् एकेन पद्येन वयं स्वागतं व्याहरामः। उपसम्बुधशेखराणां गवेषकाणां नवचिन्तकानां सुस्वागतं स्वागतमत्र कुर्वे शिव्यासपीठे बुधराज वन्द्ये। पुनश्च एवं भूते कार्यक्रमे विघ्नमुत्पादयितुं नोच्छहे झटित्येव शुश्रूषा बलवती वर्तते। अतः अत्रैव विरमामि। जयतु भारतं जयतु संस्कृतम्। धन्यवादाः आचार्यः प्रमोदचन्द्र मिश्रवर्यः भवतां मुखारविन्दात् निर्गतया सरस्वत्या एव कस्यचित् सरस्वती साधकस्य कन्यायाः एव स्वागतमत्र जातम्। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यः सर्वेषामेव आचार्यः अति प्रियतम आचार्याः वश्यवाणी कवयः आचार्य हरिकृष्ण सत्पथि महोदयात् एव अस्माकं याः अद्य मुख्य वक्तव्य सन्ति तासां आचार्यः हरिकृष्ण सत्पथि महोदय। धन्यवादाः नमस्काराः। मम वचनं श्रोतुं शक्यते? आमां महोदय सम्यक् श्रूयते। धन्यवादाः। अद्य अस्माकं परमं सौभाग्यं यत् अस्माकम् आलोचनाचक्रस्य शोभावर्धनार्थम् अस्माकम् आधारपुरुषरूपेण याः योगदानं कुर्वन्ति ताः भवन्ति कानपुर स्थित विश्वविद्यालयस्य वा महाविद्यालयस्य अध्यापिकाः डॉक्टर शोभा मिश्र महोदयाः। इतः पूर्वं प्रोफेसर प्रमोदचन्द्र मिश्र महोदयानां प्रेरणादायकम् आशीर्वचनम् अस्माभिः श्रुतम्। अहं पश्यामि अत्र बहवः एव योगदानं कुर्वन्ति, बहवः अध्यापकाः विद्यन्ते, व्यासश्री परिवारस्य सदस्याः अपि सन्ति। तेभ्यः सर्वेभ्यः सर्वप्रथमं पुनरेकवारं बारम्बारम् अभिनन्दनं शुभाभिनन्दनं च विनिवेदयामि। अद्य अस्माकं विषयः अस्ति जं विषयम् आधारीकृत्य अस्माकं
आधारपुरुषाः स्वकीयं विषय भाषणम् उपस्थापयिष्यन्ति यत् चतुष्षष्टिकलासु आलेख्यकलाः इति एका कला विद्यते। तां कलाम् आधारीकृत्य तासां महोदयानां भाषणं भविष्यति। अस्माकं भारतवर्षस्य परम्परायां बहवः कलाः सन्ति। संगीतकला, वाद्यकला, कदाचित् नृत्यकला, कदाचित् अस्माकम् आलेख्यकला, जां कलाम् आधारीकृत्य अद्य भाषणं भविष्यति। कदाचित् अस्माकं तण्डुलकुसुमावलिकला, that means the art of preparing offering from rice and flowers, यथा भवन्तः सर्वे जानन्ति। केरलीयानां यदा ओणं महोत्सवः जायते तस्मिन् समये अस्याः कलायाः महान् प्रयोगः भवति। कदाचित् पुष्पास्तरणकला, कदाचित् दशनवसनाङ्गरागकला, एवं प्रकारेण मणिभूमिका कर्मकला, सज्जारचनकला, सज्जायाः रचनं, बेड कवर इत्यादिकं कथं स्थापनीयं तत् सर्वम् अस्माकं चतुष्षष्टिकलासु एव वर्णितमस्ति। एतासु कलासु सम्प्रत्यपि अस्माकं यथा 18 विद्याः सन्ति। यथा अंगानि वेदाश्चत्वारः, मीमांसा न्यायविस्तरः, अर्थशास्त्रं, धर्मशास्त्रं, पुराणम्, आयुर्वेद, धनुर्वेद, गान्धर्ववेद इति जानि शास्त्राणि वा जाः विद्याः सन्ति। तासु विद्यासु अपि एतासां कलानां वर्णनम् अस्ति। कदाचित् एकामेव कलाम् आधारीकृत्य अस्माकम् एकमेकं महत्वपूर्णं शास्त्रम् अस्ति। यथा कामकलाम् आधारीकृत्य वात्स्यायनस्य, यथा गान्धर्वकलाम् आधारीकृत्य गान्धर्ववेदस्य, नृत्यकला, संगीतकला, गीतकला, वाद्यकला तथा चित्रकलाम् आधारीकृत्य एकमेव स्वतन्त्रं शास्त्रं विद्यते। चित्रकलायाः वा आलेख्यकला इति आर्ट ऑफ पेंटिंग भवति। आलेख्यकलायाः प्राचीनता विद्यते। तत्र वैदिककालात् आरभ्य एव आलेख्यकलायाः प्राग्वैदिकयुगे अपि यदा अस्माकम् अधिवासिनः आसन्, प्राचीनाः अधिवासिनः, तेस्तु किमपि अलक्तकादिकं द्रव्यं वनात् संगृह्य प्रस्तरस्य उपरि चित्रांकनं कृत्वा स्वकीय मनोभावमेव ते किं कृतवन्तः न अभिव्यक्ति कृतवन्तः। तत्र मेघदूते विद्यते ये त्वामालिप्य प्रणय कुपितां धातुरागै शिलायाम् आत्मानं ते चरणपतितं यावदिच्छामि कर्तुम् अश्रैस्तावत मुहुरुपचितै। एवं प्रकारेण जे चुरालुप्यते मे जे क्रूरस्तस्मिन्नपि न सहते संगमं नौ कृतान्तः। धातुरागैः शिलायाम् आत्मनः तत्र त्वामालिख्य, अत्र मेघः जक्षः कथयति स्वकीयां प्रणयिनीं प्रति, त्वाम् आलिख्य प्रणय कुपितां तव कीदृशीं तत्र तनुम् अहम् अत्र लिखामि, चित्रांकन माध्यमेन उपस्थापयामि, न प्रणय कुपिताम्। अतः कथनस्य एतदेव उद्देश्यं भवति। साहित्येन सार्धं, काव्य जगता सार्धं, मानव जीवनेन सार्धं, समाजेन सार्धं अस्या आलेख कलायाः
महानेव संपर्कः आसीत्। अद्य अस्माकं सर्वेषां सौभाग्यम् अत्र भवन्तः माननीयाः शोभा मिश्रा महोदयाः सनातन महाविद्यालयस्य संस्कृत विभागस्य यशस्विन्यः अध्यापिकाः सम्प्रति स्वकीयं भाषणम् उपस्थापयिष्यन्ति। सुहृदः ये अत्र उपस्थिताः सर्वे अवहिताः भवन्तु, सावधानाः भवन्तु। कुतः अयम् एक विषयः अतीव गुरुत्वपूर्ण विषयः। एतत् विषय माध्यमेन व्यासश्री परिवारः एतत् सूचयितुम् इच्छति यत् भारतीय ज्ञान विज्ञान प्रजुक्ति विद्या परंपरायां न केवलं ज्ञानस्य चर्चा आसीत् अपि तु कलायाः। कला नाम कौशलम्, कौशलम् नाम योगः कर्मसु कौशलम्, कौशलम् नाम स्किल। सम्प्रति किं भवति, वयं सर्वे चित्कारं कुर्मः यत् स्किल ओरिएंटेड एजुकेशन भवति, अर्थात् शिक्षायां कलायाः सन्निवेशनं भवति। सर वाद्य कला, संगीत कला, नृत्य कला, आलेख्य कला, चित्रकला, हस्तकला, एतत् किं भवति? एतत् भवति मनुष्यस्य यत् अंतर्निहितं शक्तिजातं विद्यते। अंतर्निहिता स्वतंत्रा दिव्य सत्ता काचन प्रतिभा अस्ति। तस्या प्रतिभायाः प्रकाशनं तत्र तस्मिन्नेव समये भवति यस्मिन् समये तेन तया एवं भूतस्य कलात्मकस्य भाषणं क्रियते। यदि कश्चन वा काचन चित्रकलां कर्तुं समर्थः वा समर्था भवति, वयं कथयामः यत् तस्या सविधे काचन नवनवोन्मेषशालिनी प्रज्ञात्मिका प्रतिभा विद्यते। यं कला प्रतिभायाः निदर्शनमेव। नाट्यकला भवतु वा अस्माकं जां कामपि कलाम् आधारीकृत्य यः कोऽपि जनः किमपि परिप्रकाशनं करोति, तत् परिप्रकाशनमेव अस्माकं कौशलस्य एव सूचकम्। अतः सम्प्रति अस्माकं शिक्षानीतौ जा व्यवस्था कृता, तां व्यवस्थाम् आधारीकृत्य समग्रेषु विद्यापीठेषु, विद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु ज्ञानेन सार्धं कौशलस्य अपि अध्यापनम् अध्ययनं भवेत्। ज्ञानं तु प्रसिद्धम्, 18 विद्याः प्रसिद्धाः, न हि ज्ञानेन सदृशं पवित्रं यः विद्यते तत्स्वयं योग संसिद्धि कालेन आत्मनि विन्दति। तो ज्ञानेन सार्धं शास्त्राण्यधीत्यापि भवन्ति मूर्खा जस्तु क्रियावान् पुरुषस्य विद्वान्। अर्थात क्रियावान् नाम कलावान्, जस्य सविधे प्रयोग कला विद्यते। एतदर्थम् अस्माकं शिक्षानुष्ठानेषु लैबोरेटरी इत्यस्य व्यवस्था कृता। किमर्थम्? केवलं केमिस्ट्री ग्रन्थस्य अध्ययनेन रसायन विद्यायाः अध्ययनं वा अध्यापनं समाप्तं न भवति। लैबोरेटरी मध्ये अपि अस्माभिः कार्यं कर्तव्यम्। संस्कृत भाषायाः केवलं पठनेन अस्माकं कार्यसिद्धिर्न भवति। संस्कृत भाषायां यस्य सदाचारस्य सम्पर्के, यस्य पौरोहित्यस्य सम्पर्के, वास्तुकलायाः सम्पर्के, वा अस्माकं ज्योतिर्विद्यायाः सम्बन्धे, वा अस्माकं वेदोच्चारण प्रसंगे जा कलाः एव वर्णिताः, तासां कलानाम् उपरि यावत् पर्यन्तम् अस्माकं मास्टरी वा प्रभुत्वं नागच्छति, तावत् पर्यन्तम् अस्माकम् अध्ययनं वा अध्यापनं सम्पूर्णं न भवति। अतः आगच्छन्तु, विद्यायाः अध्ययनं कलाभिः सार्धमेव कर्तव्यम्, नो चेत् अस्माकम् अध्ययनम्
असंपूर्णं भविष्यति इति एवं भूतं संदेशं प्रदातुं व्यासश्री परिवार पक्षतः एवं भूतस्य आलोचना चक्रस्य अत्यायोजनं कृतम् और तत्र तु जहाँ आधार पुरुष रूपेण अत्ययोगदानं कुर्वन्ति तास्तु नैक कला संपन्नाः अध्यापिकाः शोभा मिश्र महोदयाः तासां पुनरेकवारं सादरं शान्तरं सश्रद्धं सविनयं च अभिनन्दनम् अभिवन्दनं कृत्वा अत्र ये उपस्थिताः ज्येष्ठाः तेभ्यः सर्वेभ्यः पुनरेकवारम् अभिनन्दनं विनिवेद्य ये तु कनिष्ठाः छात्राः विद्यार्थिनः अनुसन्धातारः सन्ति तेभ्यः सर्वेभ्यः आशीर्वचनं प्रदाय विरमामि विस्तरात्। धन्यवादाः, नमस्काराः। धन्यवादाः आचार्याः। हरे कृष्ण सत्पथि महोदयाः इमे तु विश्वस्य लब्धकीर्तया विद्वांसनास्त्यत्र सन्देहस्य अवसरः उपक्रमरूपेण चतुष्षष्टि कलानाम् अर्वाचीन विद्याशाखया सह कथं सम्पर्कः करणीयः, कलां विना विज्ञानादीनां पठनमपि सम्यक् न स्यात् इति अस्मान् सन्देशं प्रदाय आशीर्वचनं प्रदत्तवन्तः। अतः वयं सर्वे कृतकृत्याः तस्याः तेषां चरणकमले नदिततिं प्रदाय इदानीं तु प्रकृतं वयं तावत् अनुसरामः। अस्तु अस्तु तर्हि इदानीम् अहं सम्प्रार्थये यत् विक्रम अजीत सिंह सनातन धर्म महाविद्यालय कानपुर मध्ये कार्यरताः भारतवर्षस्य मुख्य सम्पद्भूताः गृहीत लक्ष्मी अस्माकं स्मितवदनाः सर्वासु कलासु परिपूर्णाः जीतलक्ष्मी कान्त्ययः शोभा मिश्र महोदयाः सम्प्रार्थ्यन्ते स्वकीय वचनामृतेन अस्मान् सर्वान् एव तोषयन्तु। आचार्यः प्रोफेसर शोभा मिश्र महोदय। मान्यमान्याः अध्यक्षवर्याः सभापति महोदयाः आचार्याः हरे कृष्ण शतपथी महाभागाः मान्याः प्रस्तावकाः आचार्याः प्रमोद चंद्र मिश्र महाभागाः ममानुजाः समन्वयकाः डॉक्टर बुद्धेश्वर षडंगी महाभागाः संयोजकाश्च भ्रातरः आचार्याः प्रशांत कुमार महिला महाभागाः। अत्र सर्वेषाम् उपस्थितौ व्यासायन ट्रस्ट परिचालितं महर्षि वेद व्यास देव राष्ट्रीय गवेषणा केन्द्रं वेदव्यासः राउरकेला ओडिशातः परिचालितायाः व्यासश्री शतज्ञान दीपमालायाः तृतीयं पुष्पं वर्तते भारतीया ज्ञान परंपरा। अस्या एव 48तमं व्याख्यानमिदम्। पंचविंशत्युत्तर-द्विसहस्रतमे ख्रीष्टाब्दे जुलाई मासे 27 दिने हम अद्य शोभा मिश्रा प्रोफेसर संस्कृत विभागः विक्रमाजीत सिंह सनातन धर्म महाविद्यालयात् कर्णपुरतः उपस्थितास्मि। अद्य मम व्याख्यानस्य विषयः भारतीयायां ज्ञान परंपरायां 64 कलासु आलेख्यमिति। तस्य प्रत्येकं विभागस्य नाम ललिता देव्याः कलया सम्बद्धम्। उपोद्घाताख्या कला तापिनी धूम्रिका मरीच्याख्या ज्वालिनी रुच्याख्या सुषुम्ना भोगदा विश्वा बोधिनी धारिणी क्षमाख्या चेति सर्वाः कला एव। अत्रैव कामकला कलावती कलालापादीनां पदानां विवेचने सौभाग्य भास्कर टीकाकारः श्री भास्कर देवः 64 कला अप्पुलिखति। शार्ङ्गधरीय कथाकोशे शार्ङ्गधरीये कथाकोशे श्री श्रीधरः लिपिज्ञानादारभ्य तिरोधान पर्यन्तं 64 कलाः प्रतिपादयते यासु मारण मोचन स्तम्भनादिकाः सन्ति वामकेश्वर तंत्र संबद्धाः। श्रीधरीयायां लक्ष्मी पीठिकायां गीताद्याः कामसूत्र संबद्धा एव कलाः प्रतिपादिताः। ललित विस्तरे 96 कलाः परिगणिताः। प्रबन्धकोशे लेखन कलादि केवल विधि कला पर्यन्तं कलानां 72 भेदाः निरूपिताः।
एवं शुक्लयजुर्वेदेऽपि शैलूषमागधऋग्वादीनां कलानां संज्ञानं भवति। मागधादिवंशनर्तिपर्यन्तं कलाकाराणां 30 भेदा अप्यत्र परिगणितुं शक्यन्ते। एवं संस्कृतवाङ्मये निरूपिताः कलानां विविधाः विभागाः। कामसूत्रस्य अध्ययनेन इदं ज्ञायते यत् कामशास्त्रेषु कामस्योपायभूताश्चतुष्षष्टिकलाः त्रिधा परिगणिताः। चतुष्षष्टिकलानाम् एतासां त्रिविधाः विभागाः कलानां संख्यानेन सह एवं ज्ञातुं शक्यते। तत्र प्रथमो विभागः कामसूत्रस्य जयमंगला टीकाकारेण आचार्येण यशोधरेण कामसूत्रस्य प्रथमस्याधिकरणस्य विद्यासमुद्देशे 15 सूत्रस्य टीकायां भूमिकायां कामशास्त्रस्य कलानाम् आद्यो विभागः निर्दिष्टः। तासाम् अंगविद्यानाम् अयमुद्देशः शास्त्रान्तरे चतुष्षष्टिर्मूलकला उक्ताः। शास्त्रान्तरस्यात्र उल्लेखः वर्तते। एतदर्थं मया प्रथमः विभागरूपेण अस्य उल्लेखः कृतः। तत्र कर्माश्रयाश्चतुर्विंशतिर्मूलकलाः गीतं नृत्यं वाद्यं लिपिज्ञानम् उदारवचनं चित्रविधि पुस्तकर्म पत्रच्छेद्यं माल्यविधि आस्वाद्य विधानं रत्नपरीक्षा सीव्यं रङ्गपरिज्ञानम् उपकरणक्रिया मानविधि आजीवज्ञानं तिर्यग्योनिचिकित्सितं मायाकृतं पाषण्ड सम्यग्ज्ञानं क्रीडाकौशलं लोकज्ञानं वैचक्षण्यं संवाहनं शरीर संस्कार विशेष कौशलं चेति। अत्र चित्रविधि पुस्तकर्म लिपिज्ञानम् इमे सर्वेपि भेदाः आलेख्ये संकलयितुं शक्यन्ते। द्यूताश्रया विंशतिर्मूलकलाः तत्र निर्जीवाः 15 सन्ति सजीवाश्च 5 सन्ति। एवमेव शयनोपचारिकाः 16 मूलकलाः उत्तरश्च 4 मूलकलाः आहत्य 24 कलाः प्रथमे विभागे भवितुं शक्यन्ते। कामसूत्रीयाणां कलानां द्वितीयो विभागः प्राप्यते संप्रयोगाङ्गभूतानां कलायां समूह नाटकाख्यायिका दर्शनं पुस्तकवाचनं काव्य समस्या पूर्णम् अक्षरमुष्टिका कथनं यंत्रमात्रिका धारणा मात्रिका सम्पाठ्यं मानसी काव्यक्रिया अभिधानकोश छन्दोज्ञानं क्रियाकल्पः चित्रायोगा देशभाषा विज्ञानं चेत्यादिषु। पुस्तकर्म नाम सप्तमी मूलकलैव विस्तृतांग विद्यानां 5 स्वभान्तर्भेदेषु नेपथ्य प्रयोगाः शेखरकापीठ योजनं कर्णपत्रभङ्गाः भूषण योजनं कौचुमाराश्च योगा इति। आस्वाद्य विधानमिति 10वीं मूलकलैव वर्णितांग विद्याया विचित्र शाक यूष भिक्ष विकारा क्रिया पानकरस रागासव योजनमिति वा भेदे। उदारं वचनमिति 5वीं मूलकलैवास्ति कामसूत्रीया वैनयिकी अंगविद्या। एवं निश्चेतुं शक्यते यत् कर्माश्रिताश्चतुर्विंशतिर्मूलकला एव प्रायेण आचार्येण वात्स्यायनेन 64 अंगविद्यासु विभज्योपस्थापिताः। साम्प्रतं 64 कला अधिकृत्य विद्वद्भिर्बहुधा शोधकार्याणि क्रियन्ते। केन्द्रीय संस्कृत विश्वविद्यालयस्य भारतीयाया विद्वत् परिषदश्च संयुक्तेन तत्त्वावधानेन पर्याय श्री पुत्तगे नाम्नि मठे उडुपौ कर्णाटके सम्पादिते 51तमे अखिल भारतीये प्राच्यविद्या सम्मेलने विदुषा आचार्येण मोहन राघवन महाभागेन 18 विद्यास्थानेष्वेतासां 64 कलानाम् अन्तर्भावः सम्यक् निदर्शितः। पीपीटी माध्यमेन एव तत्र सम्यक् प्रस्तुतः विभागः प्रस्तुतः। अत्येदमप्रविधेयं यत् कामसूत्रीयाणाम् एतासां 64 अंगविद्यानां कृते प्रसिद्धं कलेति पदं वस्तुतः विद्यार्थकमेव। अतएव एतासां विवेचनं कामसूत्रस्य विद्यासमुद्देशे जातम्। कामसूत्रे एतासाम् अंगविद्यानां कृते कलापदं नैव प्रयुक्तम्। कला ही कलाकृतः सृष्टिः निष्पद्यते च सा शक्त्या विद्या पुनः बौद्धिकी क्षमता अनुष्ठीयते चेयं प्रतिभया संस्कारेण शिक्षया अध्ययनेन अभ्यासेन च।
गीत नृत्य वाद्यालेख्यादिषु सर्वास्वेव विद्यासु प्रौढत्वे प्रथमं शिक्षादिकम् अपेक्षते। अतएव एतासां कृते विद्येति पदम् एव युक्तम्। कामस्याङ्गभूतत्वादिमा अङ्गविद्यापदेन व्याहिताः कामसूत्रे। जयमंगलाकार इमां कामस्य औपैकीति पदेनोल्लिखति तत्रौपैकीं चतुष्षष्टिमाह। इमा एव चतुष्षष्टि कलाः विविधेषु संस्कृतवाङ्मयेषु व्याकृताः यथा श्रीमद्भागवत महापुराणस्य दशमेऽध्याये पूर्वार्धे पञ्चचत्वारिंशत्तमस्य अध्यायस्य षट्त्रिंशत्तमे पद्ये भगवतो श्री रामजनार्दनयोर् विद्याध्ययन प्रसंगे चतुष्षष्टिः कलाः केवलं निर्दिष्टाः। अहोरात्रैश्चतुष्षष्ट्या संयत्तौ तावती कला गुरुदक्षिणयाचार्यं छन्दयामास तुर्नृप। श्रीमद्भागवत महापुराणं पञ्चचत्वारिंशत्षष्टिः पद्यस्यास्य टीकासु टीकाकारैश्चतुष्षष्टिः कलाः सविस्तरं निरूपिताः। महापुराणस्यास्य रहस्यार्थ प्रतिपादनावसरे समये समये बहुभिः वैष्णवैः धर्मावलम्बिभिः आचार्यवर्यैः वैष्णवतोषिणी पदरत्नावली सारार्थ प्रदर्शिनी सुबोधिनी बालप्रबोधिनी गूढ़ार्थ प्रदीपिका चूर्णिकान्वितार्थ प्रकाशिनी प्रभृतयो बहुभ्यष्टीकाष्टीकिताः। किन्तु ताः सद्वा अतिशेते श्री श्रीधराचार्यस्य नाम्नैव ख्यातपदा भावार्थ दीपिका नाम्नी श्रीधरीया टीका। इयं टीका श्रीमत् परमहंस परिव्राजकाचार्य श्रीधर स्वामिना बहुत्र विषमेषु स्थलेषु भगवन्तम् आनन्दकन्दं यदुनन्दनन्दनं देवकी परमानन्दप्रदं श्रीकृष्णचन्द्रं स्वतपोबलेन साक्षात् तृतीयैवात्मानुभूतिपुरस्सरं विरचिता। ताः तत्र श्रीधर स्वामिभिः चतुष्षष्टि कलानाम् उद्देशः कृतः। चतुष्षष्ट्यहोरात्रैस्तावतीश्चतुष्षष्टि कलाः संजगृहीतुः ताश्च शैवतन्त्र प्रोक्ता लिख्यन्ते। पुनः एतासां कलानाम् उद्देशः कृतः। अत्र एकं सावधानेयं तत्त्वं वर्तते यत् शाकापूपभक्ष्य विकारा क्रियाया वर्तते सा एव पानकरसरागासव योजनम् इत्यनया क्रिया सह आहत्य एका एव कला मता कामसूत्रे। किन्तु श्रीधराचार्येण एतयोः द्वयोरेव पृथक् उद्देशः कृतः। किन्तु तदा तु परिगणनं पञ्चषष्टिः भविष्यति, चतुष्षष्टि एका कला अधिका भविष्यति। या मानसी काव्यकला वर्तते मानसी इति पृथक् कला वर्तते, काव्यकला इति पृथक् कला वर्तते। कामसूत्रे मानसी काव्यकला इति एतेषाम् एका एव कला वर्तते। किन्तु तत्र आलेख्यस्य षडङ्गत्वं तु निरूपितं। तेषाम् अध्ययनं स्थापत्य प्रसंगे करणीयमिति कृत्वा ते वंशीधरी टीकाकारः तूष्णी सञ्जाताः एतदर्थं तथा आलेख्यस्य षडङ्गात् अस्माभिः प्राप्यन्ते। किन्तु षडङ्गानाम् उल्लेखः तत्र प्राप्यते, किन्तु आलेख्यस्य विस्तरेण चर्चा यद्यपि अत्यन्तं विस्तृता वर्तते वंशीधरी टीका, तत्रापि आलेख्यं विस्तरेण न प्रतिपादितम्। एवमेव सर्वासु टीकासु गूढार्थ प्रतिपादिका वर्तते, तत्र चूर्णिकापि टीका वर्तते। चूर्णिका टीकायामपि आलेख्यस्य चित्ररूपेणैव उल्लेखः जातः। सर्वेषामपि सङ्कलनं मया अत्र कृतं, सर्वेषामपि पद्यानां पृथक् पृथक् सङ्कलनं मया अत्र कृतं, किन्तु समयस्यापि सीमा वर्तते। सौभाग्य भास्कर भाष्यस्य चतुष्षष्टि कलाः भिन्ना एव सन्ति। अत्र 18 लिपिबोधस्थल लेखन शीघ्र वाचने चित्रं बहुविध भाषा ज्ञानं तत्कविता श्रुत निगदिता द्यूतम्
एतदनन्तरं वेदा उपवेदाश्चत्वारः शास्त्रषडङ्ग षटके द्वे तन्त्रपुराणस्मृतिकं काव्यालङ्कारनाटिकादिद्वे शान्तिर्वश्याकर्षणादिद्वेषोच्चाटनमारणादिषट् गतिजलदृष्ट्याज्ञायुध वाग्वेतः स्तम्भ सप्तकं शिल्पम् एवं यह विभाग कृता सह विभाग मया प्रस्तुतव्यः। अष्टादश लिपि बोध आद्या कला आलेख्येन सम्बद्धा, अष्टादश लिपि लेखनम् आलेख्येन सम्बद्धम्, अष्टादश लिपि शीघ्रवाचनम् एतदपि आलेख्येन सम्बद्धम्। चतुर्थी या कला वर्तते तच्चित्रम्। बहुविध भाषा ज्ञानम, बहुविध भाषा कविता श्रुतम, बहुविध भाषा कविता निगदितम द्यूतम अष्टौ कलात्र अत्र तदनन्तरं नव कलात द्वादश कला पर्यन्तं चत्वारो वेदाः, चत्वारश्च वेदाः, षड् वेदाङ्गाः, षट् शास्त्राणि, अष्टविंशतिः कला यावत् पूर्णा सञ्जाता। तदनन्तरं तंत्र विद्या, पुराणानि, स्मृतयः, काव्यानि, अलङ्काराः, नाटिकादिद्वे शान्तिः, वश्यम्, आकर्षणं, विद्वेषः, उच्चाटनं, मारणं, गतिस्तम्भनं, जलस्तम्भनं, दृष्टिस्तम्भनं, अग्निस्तम्भनं, आयुधस्तम्भनं, वाक्स्तम्भनं, वेतस्तम्भनं, गजहय रथ नरशिक्षाः, सामुद्रिक विद्या, मल्ल विद्या, सूद विद्या, गारूढ विद्या, ततं सुशिरम्, आनद्धं, घृणम्, इन्द्रजालं, नृत्यं, गीतं, रसवादः, रत्न परीक्षा, चौर्यं, धातु परीक्षा, अदृश्यत्वं चेति चतुष्षष्टिः कलाः। शुक्रनीतिकारेण शुक्रनीतेः मिश्रखण्डे विद्या कलयोर्भेद निर्देश पुरस्सरं विभागाः प्रस्तुताः। यत् स्यात् सम्यक् वाचि कर्म विद्याभिसंज्ञकम्, यत् स्यात् सम्यक् वाचि कर्म विद्याभिसंज्ञकम्, शक्तो मूकोऽपि यत् कर्तुम् कला संज्ञं तु तत्स्मृतम्। यानि वाङ्मयानि भवन्ति वाचं विना येषां निष्पत्तिरेव न भवति तानि वाचा सम्पाद्यमानत्वाद् विद्यास्थानीयाः। सन्ति इमानि द्वात्रिंशत् कर्माणि यानि वाचं विनैव सम्पाद्यमानत्वात् कलास्थानीयाः सन्ति। पुनः चतुष्षष्टिः। ललिता सहस्रनाम ग्रंथस्य सौभाग्य भास्कर टीकायां श्री भास्कराचार्य विद्याः कलाश्च संयोज्य चतुष्षष्टिः भेदान् प्रस्तौति। वेदायमे अस्माभिः दृष्टाः। शुक्रनीतिकारेण एतः पृथगेव विभागः कृतः। तत्र विद्याः द्वात्रिंशत्, चत्वारो वेदाः, चत्वारः उपवेदाः, षड्वेदाङ्गानि, अष्टादश विद्याः एवं कलाश्च पुनः चतुष्षष्टिः। एवं द्वात्रिंशत् विद्यास्थानीयाः वेदाः पृथक् सन्ति, चतुष्षष्टिः कलाः भिन्नाः सन्ति। तासु षट् शिल्पशास्त्रान्तर्गताः कलाः याः सन्ति प्रासाद निर्माण कला, प्रतिमा निर्माण कला, आराम निर्माण कला, गृह निर्माण कला, दुर्ग निर्माण कला, वाप्यादि निर्माण कला। एमाः षट् एव कलाः अस्माकम् आलेख्ये सङ्कलिताः, आलेख्येन पूर्णरूपेण सम्बद्धा। यतो प्रतिमा निर्माण कला तु स्पष्टमेव चित्रसूत्रे वर्णिता एव। एतदर्थम् एतासां साक्षात् सम्बद्धा वर्तते आलेख्यकलयाः। एतदनन्तरं सप्त गान्धर्ववेदान्तर्गताः, 10 आयुर्वेदान्तर्गताः, 5 धनुर्वेदान्तर्गताः, 8 वन्यकलाः एवं 36 कलाः सञ्जाताः। पुनः शुक्राचार्येण अहं किञ्चित् झटिति वदामि, संकलन गणनापि कर्तुम् अस्माभिः शक्यते। 6, 7, 10, 5, 8 एवं 36 कलाः भवन्ति। पुनः शुक्राचार्य 32 अन्या व्यवहारोपयोगिन्यः
कलाः प्रतिपादयन् कलानां संख्यां चतुष्षष्टिं करोति। तद्यथा वापि प्रासादादि समभूमि क्रियाकला वाद्यानां यन्त्राणां च कृतिकला हीन मध्यादि वर्णैर्वस्त्रादि रंजन कला जलवायुरग्नि संयोगैर्यंत्र निर्माण कला नौका रथादि यान कृति ज्ञान कला सूत्रादि रज्जुकरणं तंतु संयोगैः पटबंध कला रत्नानां वेदादि सद संज्ञानं स्वर्णादि याथात्म्य विज्ञानं कृत्रिम स्वर्ण रत्नादि क्रिया ज्ञानं स्वर्णाद्यलंकार कृतिः अलंकारेषु लेपादि सत्कृतिः चतुर्णामेव एकत्र समाहारः वर्तते। चर्मणां मार्दवादि क्रिया ज्ञानम पशु चर्मांग निर्धार क्रिया ज्ञानम दुग्ध दोहन विज्ञान कला कंचुकादीनां कलात्मकं सीवनम द्रव्यादि विस्तरण कला वस्त्र सम्मार्जनम भांड मार्जन कला क्षुरकर्म कला तिलमांसादि स्नेह निष्काशन कला सूर्याद्याकर्षण वृक्षारोहण कला मनोनुकूल सेवा प्रतिज्ञान कला वेणु तृणादि पत्राणां प्रतिज्ञान कला काचपात्रादिकरण विज्ञानम जलानां संसेचनम संहरण कला लोहाभिसार शास्त्र शस्त्रास्त्र प्रतिज्ञान कला गजाश्व विषोष्ट्राणां कल्याणादि क्रिया कला शिशु संरक्षण धारण क्रीडन कला अपराधि जन सुयुक्त ताडन ज्ञान कला नाना देशीय वर्णानां सुरंग लेखन कला तांबूल रक्षादि कृति कला आदानम आशुकारित्वं प्रतिदानं चिरक्रिया एवं इमा भिन्ना एव कलाः सन्ति। अत्र सन्ति बौद्धानामपि भिन्नाः कलाः। ललित विस्तरे 92 कलाः उल्लिखिताः सन्ति। 96 कलाः उल्लिखिताः सन्ति बोधिसत्त्वस्य वर्णन प्रसंगे तत् लंघिते लितो मुद्रायां वर्णायां संख्यायां सालं वेद धनुर्वेदे जविते प्लविते तरणे श्वस्ते हस्तिग्रीवायां अश्वपृष्ठे रथे धनुष्कलापे स्थैर्यस्थाम्नि सुशौर्ये बाहुव्यायामे अंकुशग्रहे पाशग्रहे उद्याने निर्याणे अवयाने मुष्टिबन्धे पदबन्धे शिखाबन्धे छेद्ये भेद्ये दालने स्फारणे अक्षुण्ण वेदित्वे मर्म वेदित्वे शब्द वेदित्वे दृढ़ प्रहारित्वे अक्षर क्रीडायां काव्यकरणे ग्रंथे चित्रे अष्टत्रिंशत्तमे स्थाने चित्रे इति आपतितम्। चित्रम् आलेख्यं चित्रमत्र आलेख्य कृते एव प्रयुक्तं। तदनन्तरं रूपे रूपकर्मणि इति बहुनां कलानां वाद्ये नित्ये गीते पठिते आख्याने हास्ये लास्ये नाट्ये विडम्बिते माल्यग्रथने संवाहिते मणिरागे वस्त्ररागे मायाकृते स्वप्नाध्याये शकुनिरुते स्त्रीलक्षणे पुरुषलक्षणे अश्वलक्षणे हस्तिलक्षणे गोलक्षणे अजलक्षणे मिश्रलक्षणे कौतुकेश्वरलक्षणे निर्घण्टे निगमे पुराणे इतिहासे वेदे व्याकरणे निरुक्ते शिक्षायां छन्दस्विन्यां यज्ञकल्पे ज्योतिषे सांख्ये योगे क्रियाकल्पे वैशिके वैशेषिके अर्थविद्यायां बारहस्पत्ये औंधीर्ये आसुर्ये मृगपक्षिरुते हेतुविद्यायां जलयन्त्रे मधुच्छिष्टकृते सूचिकर्मणि विरलकर्मणि विरलकर्मणि इति वर्तते 94 कला एषा नक्काशी विरलकर्म नक्काशी इति कृते प्रयुक्तम्। एतत् प्रथमं वारं कस्मिंश्चित् अपि ग्रन्थे अस्माभिः प्राप्यते यत् नक्काशी अपि तत्र प्राप्यते स्म। पत्रच्छेदे गन्धयुक्तौ विरलकर्मणि या इयं कला वर्तते आलेख्येन साक्षात् सम्बद्धा वर्तते। चित्रे विरलकर्मणि इति कलाद्वयम् अत्र अस्माभिः द्रष्टुं शक्यते ययोः वर्तते कलया आलेख्येन सह साक्षात् सम्बद्धः। प्रबन्धकोशे अपि 270 कलाः वर्तन्ते। अपराजित पृच्छायां कलानां विशेषेण प्रयोगः वर्तते। इदानीम् अहं मम व्याख्यानस्य द्वितीये पक्षे आगच्छामि यदस्ति आलेख्यम्। एवं संस्कृतवाङ्मये 64 कलाः अधिकृत्य ये विभागाः
प्राप्यन्ते तेषां सम्यक् अध्ययनानन्तरं वयम् आलेख्यस्य येऽपि विशेषाः सन्ति तेषां समायोजनं ततः कर्तुं पारयामः इति मम विश्वासः वर्तते। आलेख्यमिति वर्तते आम् उपसर्गपूर्वकात् लिखधातोः नति प्रत्यये कृते क्रीडे निष्पद्यते आलेख्यमिति पदम्। चित्रमिति हेमचन्द्रः। आलेख्यस्य रूपभेदाः प्रमाणानि भावलावण्ययोजनं सादृश्यं वर्णिकाभङ्गः इति चित्रं षडङ्गकम् इति परानुरागजननान्यात्मविनोदार्थानि च भवन्ति आलेख्यस्य षड् अङ्गानि। आलेख्यं चित्रमधिकृत्य अस्माकं संस्कृतवाङ्मये महता विस्तरेण प्रतिपादनं जातं, किन्तु तत्र सन्ति विष्णुधर्मोत्तर पुराणस्य चित्रसूत्रं, नग्नगीतः चित्रसूत्रं, मानसोल्लासः, एवमेव समराङ्गणसूत्रधारः, अपराजितपृच्छा, एवं चित्रसूत्रमधिकृत्य स्वातन्त्र्येण विरचिताः ग्रन्थाः। तत्रापि वैशिष्ट्येन अस्ति विष्णुधर्मोत्तरपुराणीयं चित्रसूत्रम्। चित्रसूत्रमधिकृत्यापि मदीयम् अत्यन्तं महत्वपूर्णं शोधकार्यं वर्तते। मम दृष्ट्या चित्रसूत्रं विष्णुधर्मोत्तरपुराणस्य सम्पूर्ण एव तृतीयः खण्डः वर्तते, किन्तु सामान्येन चित्रसूत्रं विष्णुधर्मोत्तरपुराणस्य तृतीयस्य खण्डस्य 35तमात् अध्यायात् 43तम अध्यायपर्यन्तमेव विद्वद्भिः स्वीक्रियते, यतोहि तत्र एव साक्षात् चित्रसूत्रस्य उल्लेखः समाप्तं चेदं चित्रसूत्रम् इति उल्लिखितम्। अतः अयमपि शोधस्य अपरः विषयः वर्तते। अहं चित्रसूत्रीयः यः आलेख्यविधानं वर्तते तम् अधिकृत्य अत्र किञ्चित् प्रस्तोतुम् इच्छामि। विष्णुधर्मोत्तरपुराणस्य प्रसिद्धे चित्रसूत्रे चित्रं हि कलानां प्रवरम् उद्घोषितम्। कलानां प्रवरं चित्रं धर्मकामार्थमोक्षदं मङ्गल्यं प्रथमं चैतद् गृहे यत्र प्रतिष्ठितम् यत्स्याद् वाचि सम्यक् कर्म। एतत्तु शुक्लनीते परिभाषयान्या परिगणितासु चतुष्षष्टिकलासु सन्ति। काश्चन वाचा सम्पाद्यमानत्वात् विद्यास्थानीयाः, काश्चन पुनः वाचं विनैव सम्पाद्यमानत्वात् कलास्थानीयाः। चित्रकला यसंशयं कलैव। विष्णुधर्मोत्तरपुराणस्य तृतीये खण्डे 35तमात् अध्यायात् 43तमम् अध्यायं यावत् विस्तृते चित्रसूत्रे चित्रकलाया उत्पत्तिः, विषयविभागः, मानपुरस्सरः प्रत्यङ्गविभागः, चित्रभेदाः, चित्रगुणाः, चित्रदोषाः, चित्रेण लाभाः सविस्तरं प्रतिपादिताः। चित्रसूत्रेऽस्मिन् चित्रपदम् आलेख्यं, खातचित्रं, प्रतिमा, पुस्तकर्मपि द्विविधं, घनं सुशिरं च, पटचित्रं चेति सर्वासां कलानां कृते प्रयुक्तम्। यथोक्तं तत्रैव 45तमे अध्याये यथा चित्रं तथैवोक्तं खातपूर्वं नराधिप सुवर्णरूप्यताम्रादि तच्च लोहेषु दर्शयेत् शिलादारुषु लोहेषु प्रतिमाकरणं भवेत् अनेनैव विधानेन यथा चित्रम् उदाहृतम् तथानेन विधानेन पुस्तकर्म विधीयते द्विविधं तच्च कथितं घनं सुशिरमेव च घनैर्लोहैः शिलाभिश्च दारुमृद्भिः सदा भवेत् चर्मणा सुशिरः कार्यो दारुलोहैस्तथैव च देयो मृत्तिकया लेपः पुस्ते चर्म कृते दृढः सूत्रेणेन विधानेन चित्रं वस्त्रे तथा लिखेत्। अत्र लिखधातोपेन अस्माभिः ज्ञायते यत् विष्णुधर्मोत्तरपुराणकारस्यापि आलेख्यमिति पदम्
मान्यमेव। प्रथममहम् एतेषाम् अध्यायानां प्रतिपाद्यं प्रस्तोतुमिच्छामि, अनन्तरं चित्र आलेख्य विधानस्य विवेचनं करिष्यामि। 35तमे अध्याये 18 पद्येषु आयामोच्छ्राय वर्णनः प्राप्यते। 36तमे अध्याये 46तमेषु तमासु गद्यपङ्क्तिषु 6 पद्येषु च प्रमाणवर्णनः, प्रतिमानां प्रमाणवर्णनः वर्तते। 37तमे अध्याये 17 पद्येषु मानसामान्यवर्णनः, 38तमे अध्याये 27 पद्येषु प्रतिमालक्षणवर्णनं प्राप्यते। 39तमे अध्याये 51 पद्येषु क्षयवृद्धिः प्राप्यते। 40तमे अध्याये 30 पद्येषु रङ्गव्यतिकरः आलेख्यस्य भेदेषु वर्तते, रङ्गव्यतिकरः प्राप्यते। एवमेव 41तमे अध्याये 15 पद्येषु वर्तनाभेदाः वर्णिताः। 42तमे अध्याये 84 पद्येषु रूपनिर्माणं वर्णितम्। एवमेव 43तमे अध्याये 39 पद्येषु शृङ्गारादि भावकथनं वर्णितम्। एवं प्रत्येकम् अध्यायः अत्र महत्वपूर्णं वर्तते। आलेख्यस्य प्रत्येकं भेदस्य अत्र विस्तरेण विवेचनम् अस्माभिः प्राप्यते। एकस्मिन्नेव संक्षिप्ते व्याख्याने तेषां समेषामेव एक सम्यक् प्रतिपादनम् असम्भवमेव, किन्तु अहं स्वसामर्थ्येन यत्किञ्चित् प्रस्तोतुं शक्नोमि तदत्र उपस्थापयामि। चित्रोत्पत्ति अत्यन्तं मनोरमा वार्ता वर्तते। अत्र पूर्वमहं सूचयामि यत् अस्यैव विष्णुधर्मोत्तरपुराणस्य 3. खण्डस्य प्रथमेऽध्याये अर्चायाः कृते प्रतिमानां निर्माणस्य का आवश्यकता अस्मिन् कलियुगे वर्तते तस्य विस्तरेण वार्ता वर्तते। सापि कथा अत्यन्तं रुचिकरा वर्तते। तत्र कलौ युगे तिष्ये प्राप्ते कलौ युगे अर्चा एव साक्षात् जनानां हितकरी वर्तते। यतोहि सतयुगे द्वापरे त्रेतायुगे तु ये देवताः भवन्ति स्म, ते देवाः अस्माभिः सह एव निवसन्ति स्म। यथा भगवता कृष्ण अवतारः जातः, यथा रामभद्रस्य भगवता रामभद्रस्य अवतारः जातः, तदानीं देवाः पृथिव्यां मर्त्यलोके आगत्य नरैः सह निवसन्ति स्म। एतदर्थं तेषां सान्निध्यम् अस्माभिः प्राप्यते स्म। कलौ कदाचित् देवाः मर्त्यलोके नावतरिष्यन्ति, तदा किं भविष्यति? जनानां कल्याणं कथं भविष्यति? एतदर्थमेव अर्चा करणीया। अर्चा इति प्रतिमा अस्माकं कृते साक्षात् भगवतः रूपेण आशीर्वाद प्रदानाय भवितुम् अर्हम्। अर्चानाम् अत्यन्तं महत्वपूर्ण अर्चानां महत्वम् अत्यन्तं प्रभावपूर्णं तत्र प्रतिपादितं, तत एव अस्माभिः द्रष्टव्यम्। चित्रोत्पत्ति चित्रसूत्रे सर्वप्रथम चित्रोत्पत्तिः वर्णिता। पुरा नारायण नाम ऋषिर्वञ्चनार्थाय प्रस्तुतासु देवस्त्रीषु लोकानां हितकाम्यया सहकाररसं गृहीत्वा उर्व्यां वरस्त्रियं चकार।
चित्तेन तेन रूपयुक्ता वराप्सराः संजाता सा एव उर्वशीति नाम्ना प्रसिद्धा। नारायणमुनेः लक्षण संयुता एतस्मादेव चित्रादुत्पन्ना अस्माकं चित्रकला। कथेयं विश्वधर्मोत्तरे पुराणे तृतीये खण्डे 35तमे अध्याये वर्णिता चित्रोत्पत्तेः बहुधा निरूपिता ग्रन्थेष्वन्येषु। विषय विभागः चित्रेषु हंसः भद्रः मालव्यः रुचकः शशकश्चेति भेदेन पंचविधा पुरुषाः निर्मीयन्ते। अयमेव विषय विभाग इति कथ्यते। हंसो भद्रोऽथ मालव्यो रुचकः शशकस्तथा विज्ञेया पुरुषा पञ्च तेषां वक्ष्यामि लक्षणम्। उच्छ्रायायाम तुल्यास्ते सर्वे ज्ञेया प्रमाणतः स्वेनेवाङ्गुलमानेन शतमष्टाधिकं भवेत्। प्रमाणं नृपहंसस्य भद्रस्य तोषदुत्तरं चतुर्भिरधिकं ज्ञेयं मालव्यस्य तथा नृप। शतं च रुचकस्योक्तं दशोनं शशकस्य च। एवं शतम् अङ्गुलमानेनैव अर्चानां प्रतिमानां निर्माणं भवितुं शक्यते भवति स्म। एतदर्थं 100 अङ्गुलं मध्यमं मानं। तदनन्तरं शताद् 100 रुचकस्य मान 100 भवति। तदनन्तरं अष्टाधिकं मालव्यः आयामोच्छाय तुल्यतया दीर्घतरो भवति। मालव्यस्य प्रमाणं 18 शतमङ्गुलं भवति। मालव्यस्य 8 शतमङ्गुलं भवति। भद्रस्य 4 शतमङ्गुलं भवति। 18 शतमङ्गुलं मालव्यस्य मानं 14 शतमङ्गुलं भद्रस्य मानं 8 शतमङ्गुलं हंसपुरुषस्य मानं 100 रुचकस्य मानं और शशकस्य च 90 अङ्गुलं भवति। एवं अङ्गुलमेतत् प्रतिमाया स्वेनैवाङ्गुलमानेन निश्चीयते। स्वाङ्गुलमानं हि प्रायेण सर्वेष्वेव चित्रलक्षणग्रन्थेषु स्वीकृतं विद्वद्भिः। नग्नजिता स्वकीये चित्रलक्षणे प्रतिमाया मूर्तेर्वा अङ्गुलमानमेव स्वाङ्गुलत्वेन निर्धारितम्। उत्सायश्चक्रवर्तिनां स्वाङ्गुले परिमाणतः 800 ज्ञेयं कदाचिन्न पराङ्गुले। यः निर्माता वर्तते तस्यैव अङ्गुलमानेन निर्माणं करणीयः इति स्पष्टः निर्देशः। स्वकीयाङ्गुलमानेन मुखं स्यात् 12 अङ्गुलं मुखमानेन कर्तव्या सर्वावयवकल्पना। मत्स्यपुराणम् इति। एवमेव अर्थशास्त्रेऽपि 8 यव मध्यमा अङ्गुलम् 8 यवं मध्यमस्य पुरुषस्य मध्यमाया अङ्गुल्या मध्यप्रकर्षो वाङ्गुलम्। भद्रपरिमाणेन एवं हंस परिमाण एव अत्र आदर्शरूपेण स्थापितः। किन्तु भद्रपरिमाणेन ब्राह्मणाः, मालव्यपरिमाणेन किन्नरोरग राक्षसाः, लज्जावत्य कुलस्त्रियश्च, रुचकपरिमाणेन यक्षाः स्त्रियश्च, शशकपरिमाणेन मानवाः, हंसमानेन च देवानां प्रतिमाः निर्मीयन्ते। कार्याभद्र प्रमाणेन ब्राह्मणाश्च नरेश्वर। विष्णुधर्मोत्तर पुराण। रुचकस्य तु मानेन वैश्या कार्यास्तथा स्त्रियः। मालव्य परिमाणेन किन्नरोरग राक्षसाः। रुचकस्य प्रमाणेन यक्षा कार्या नराधिप। शशकस्य प्रमाणेन प्रधानं मानवं लिखेत्। मालव्यमानतः कार्या लज्जावत्य कुलस्त्रियः। रूपवत्यस्तथा कार्या पत्न्यो मनुजसत्तमा। मातरः स्वेन रूपेण तथा कार्या नराधिप। मानपुरस्सरः प्रत्यङ्ग विभागोऽपि अत्र अत्यन्तं महत्वपूर्णः वर्तते। चित्रसूत्रे हंसपुरुषस्य मानमधिकृत्य प्रतिमाया आयामोच्छाय वर्णनं प्राप्यते। वर्णनेऽस्मिन् प्रतिमाया दैर्घ्यमेव निरूपितम्। प्रथमं दैर्घ्यं निरूपितं, तदनन्तरं प्रत्यङ्ग विभागोऽपि अस्माभिः प्राप्यते।
द्वादशांगुल विस्तारस्ताल इत्यभिधीयते आगुल्फं तच्चतुर्भागं पादोच्छायः प्रकीर्तितः दौचतालो तथा जंघे पादतुल्यो च जानने जंघातुल्यौ तथा चोरो नाभिस्तालं तु मेढ्यतः तावच्चनाभिहृदयं हृदयात् कण्ठ एव च कण्ठस्थालत्रिभागः स्यात् तालं च वदनं भवेत् ताल षड्भागमप्युक्तं ललाटोपरि मस्तकं मध्ये मेढ्रम् हंस पुरुषस्य या आकृतिर्भवति। अत्र मया दत्तम् एकं चित्रं मया दत्तं यस्मिन् द्रष्टुं शक्यते। हंस पुरुषस्य मानमधिकृत्य अर्चा अस्माभिः निर्मीयते यदा तदा मध्ये पुरुष आकृतौ मध्ये मेढ्रं निश्चेतव्यम्। मेढ्रतः उपरि 54 अंगुलपर्यन्तं स्थानं वर्तते तथा अधस्तादपि 54 अंगुलमानपर्यन्तं स्थानं वर्तते। पादतलात् मेढ्रपर्यन्तं यः विभागः वर्तते तस्य विभागस्य कृते स्पष्ट निर्देशः वर्तते। अधस्तादेव उपरि अस्माभिः गन्तव्यम् इति निर्देशः वर्तते। अत्र मानं तालरूपम्। तालो हि 12 विस्तारः। यतो हि प्रतिमायाः उच्चायः अस्माभिः वर्ण्यते तदर्थम् उच्चाय कृते यः मानः तस्य केवल एकमेकम् अङ्गुलम् अधिकृत्य अस्माभिः तत्र निर्णयः कर्तुं न शक्यते। तदर्थं तत्र ताल इति मानं निश्चितं तत्र वर्तते। मानं तालरूपं। तालो हि 12 विस्तरः। 12 अंगुलानां यः विस्तरः वर्तते स एव एकः तालः। तो तालः 12 विस्तारः। प्रतिमायाः चतुर्थो भागः गुल्फपर्यन्तम् उच्छायो भवति। द्वौ तालौ 24 जङ्घे भवतः। पादतुल्ये जङ्घायाः मानस्य चतुर्थांशः। पादतुल्ये षडङ्गुले जानुनी 24 ऊरू मध्ये मेढ्रं मेढ्यतः 12 नाभे हृदयं 12 हृदयात् कण्ठः 12 कण्ठश्चतुरङ्गुलः। कण्ठस्य उच्चाय 4 भवति। कण्ठात् 12 वदनं वदनात् ललाटोपरि ताल षड्भागम्। तालं वर्तते 12 विस्तारः। 12 अंगुलानां षड्भागः वर्तते ताल अंगुलद्वयम्। तो अंगुलद्वय विस्तारः वर्तते ललाटोपरि मस्तकम्। एवं प्रतिमायाः उच्चायः निर्धारितः। प्राचीन भारतीय मूर्ति विज्ञानाख्ये ग्रंथे प्रदर्शितायाः देव प्रतिमासु परिणामानां येषां तद्वत् प्रयोगोऽपि दरीदृश्यते। मथुरा संग्रहालयात् कुषाणकालीनायाः पद्मपाणेर अवलोकितेश्वरस्य स्थानकमूर्तेः प्रत्यङ्ग विभाग आयामोच्छायत्वे च विष्णुधर्मोत्तर पुराणस्य चित्रसूत्रमधिकृत्यैव मन्ये निर्धारिते। हंसपुरुषस्य आयामोच्छायः चित्रेण अस्माभिः द्रष्टुं शक्यते, किन्तु अत्र पीपीटी प्रस्तोतुं न शक्नोमि। तत्र सर्वमेव निर्दिष्टम्। आयामोच्छायः प्रत्यङ्गमानं पीपीटी मध्ये वर्तते, किन्तु अत्र द्रष्टुं न कारयामि, तत्र समयः लगति। हंसपुरुषस्य आयामोच्छायमानमत्र प्रदर्शितम्। यानि प्रमाणान्यत्र दत्तानि किम्? 24 अंगुले जंघे षडंगुले जानुनी 24 अंगुले ऊरू मध्ये मेढ्यं मेढ्यतः 12 अंगुला नाभि 12 हृदयं हृदयात् 12 कंठः कंठश्चतुरंगुलः कंठात् 12 वदनम् और वदनात् 12 अंगुलद्वयं मस्तकं ललाटोपरि मस्तकं अंगुलद्वयम्। अत्र एक पाठान्तरो वर्तते जानुनीति अंगुलम् और पादोच्छ्रायः आधारात् पीठिकातः पादस्य उच्छ्रायः वर्तते, तदपि अंगुलत्रयात्मकं भवितुं शक्यते। एवं अत्र विचारः करणीयः।
प्रमाणेनानेन विष्णुधर्मोत्तर पुराणस्य कुषाण कालात् ख्रीष्टस्य द्वितीयाब्दे प्राचीनत्वमपि स्थीयते। भामालंकारे द्वितीये परिच्छेदे प्रहेलिकाया वर्णने रामशर्माच्युतोत्तरे इत्युल्लेखेऽपि विष्णुधर्मोत्तरस्य पुराणस्य कालः पंचमात् ख्रीष्टाब्दात् प्रागेव निश्चीयते। रमेशचंद्र चतुर्वेदी महाभागानामपि इयमेव स्थापना। एवमेव प्रत्येकम् अंगस्य परिणामोपरि विष्णुधर्मोत्तरे पुराणे सूक्ष्मेक्षिकया प्रतिपादितः। तस्य परिणामस्य मया सर्वेपि एवं तृतीये खंडे षट्त्रिंशत्तमे अध्याये प्रथमे गद्यांशे हंस पुरुषस्य प्रतिमायाः मूर्धातः ग्रीवापर्यन्तं केवलं मूर्धातः ग्रीवापर्यन्तम् अहम् उत्सायः परिणामः। अत्र सन्ति केचन पारिभाषिकाः शब्दाः। उत्सायः, आयामः, विस्तारः, विस्तरः, परिणामः, दैर्घ्यम्, इमे सर्वेपि पारिभाषिकाः शब्दाः सन्ति। उत्सायः उत्साय लेंथ इति कृत्वा प्रयुक्तः, विस्तरः अपि प्रयुक्तः, आयामः एवं सन्ति। तत् तेषां सर्वेषामपि पदानाम् अस्माकं सम्यक् मनसि स्थापनं कृत्वैव अयं प्रत्यङ्गमान विभागः अध्ययनीयः। मूर्धा मस्तक 12 अंगुलः, मस्तक 12 परिणाम मूर्धा 12 अंगुलः एवं भवितुं शक्यते। ललाटम् उत्सायः 4 अंगुलः, परिणामः 8 अंगुल, शंखौ कनपटी 4 अंगुलः, गन्धौ अंगुलद्वयम्, परिणामः एतयोः वर्तते 5 अंगुलः, हनिः 4 अंगुलः, कर्णौ एकः कर्णः 4 अंगुलः, परिणामः अंगुलद्वयम्, कर्णमध्यरन्ध्रः 1 अंगुलं केवलं, पालिः अनियमेन, कर्णस्य गुटिका पालिः यत् अधस्तात् वर्तते तत्तु पालिः। भगवतः बुद्धस्य तु पालिः अनियमेनैव निर्मीयते कलाकारैः। पालिः सर्वथा अनियमेन भवितुं शक्यते। नासा त्रिकायामा अंगुलद्वयम् 4 अंगुल परिणामः, नासापुटौ 1 अंगुलम्, अंगुलद्वय परिणामः, नासौष्ठमध्यम्, नासातः ओष्ठपर्यन्तं यत् स्थानं वर्तते अर्धांगुलम्, उपरिओष्ठम् अंगुलम्, आस्यं मुखम् 4 अंगुलः, उत्सायः त्रिमुखम् अंगुलद्वयम्, 40 दन्ताः भवन्ति। हंस पुरुषस्य आकृतौ मुखे वदने 40 दन्ताः भवन्ति। प्रत्येकं दत्तस्य उत्सायत्वं वर्तते अर्धांगुलम्। 8 दंष्ट्राः दाः, 8 दंष्ट्राः 1/12 अंगुल और परिणाम वर्तते अंगुल मात्रम्। नेत्रं 3 अंगुलम्, कृष्ण मंडल नेत्रस्य त्रिभागम् अंगुल मात्रम्। तारा नेत्रस्य त्रिभागः 3 अंगुलम्, 1 नेत्रस्य त्रिभागम्। कृष्ण मंडलम् 1 अंगुलम्, 1/5 3 अंगुलम्। भ्रूः अर्धांगुलम्, भ्रू आयामः 4 अंगुल परिणामः। भ्रुवोः अन्तरः 2 अंगुलम्। नेत्रांत कर्ण विविरः 4 अंगुलम्। ग्रीवा दशांगुलोच्छाया, ग्रीवा दशांगुलोच्छाया, ग्रीवायाः परिणामः परिधिः 21 अंगुल पर्यन्तम्। एवं विष्णुधर्मोत्तर पुराणस्य तृतीये खण्डे 37 अध्याये प्रथमे गद्यांशे उत्तरार्धे हंस प्रमाणस्य पुरुष प्रतिमायाः ग्रीवातः अधस्तात् पादपर्यन्तं प्रत्यङ्गमानमपि विधिवत्
निरूपितम्। षोडशाङ्गुलम् स्तनान्तरम् षडङ्गुलम् स्तनजत्वन्तरम् षोडश बाहुमूल परिणाम द्वादशाग्रे सप्ताङ्गुलम् करतलम् पञ्चाङ्गुलम् विस्तृतम् पञ्चाङ्गुल प्रमाणा मध्यमिका तत्पूर्वदलहीना करतलस्य विवेचनं वर्तते तत्पूर्वदलहीना प्रदेशिनी तत्तुल्या चानामिका तत्परिहीना कनिष्ठिका। एवं वर्तते विधानम् सर्वाः समत्रिभागपर्वाः सव्वा एव अङ्गुल्यः समत्रिभागपर्वाः भवन्ति। पूर्वार्धा नखा या पूर्वभागस्य अर्धभागात्मकाः नखा भवन्ति तदस्माभिः प्रत्यक्षमपि कर्तुं शक्नुवन्ति। चतुरङ्गुलम् अङ्गुष्ठम् द्विपर्वः अंगुलम द्विपर्वः भवति। अंगुले अंगुलम त्रिपर्वात्मकं न भवति। अंगुलम अंगुलः द्विपर्वः जठर परिणामो द्वाचत्वारिंशाङ्गुल अंगुलः जठर परिणामो वेद्य प्रमाणाभ्याम् अंगुलं नाभिः कटिरष्टादशाङ्गुल विपुला विपुला अत्र कटे अपि तस्य परिणामः परिधि इति विपुला इति अन्यत् पदम् तत्परिधिश्चतुश्चत्वारिंशत् कटिरष्टादशाङ्गुला विपुला तत्परिधिश्चतुश्चत्वारिंशत् विपुला विस्तारः। चतुरङ्गुल विस्तृतौ विष्णौ षडङ्गुलम् तावत् परिणाममेत्रम् तन्मध्यतः ऊरो चतुरङ्गुलम् तद्विगुण परिणामाङ्गुल विपुले जानुनी तद्विगुण परिणामम् चतुर्भागम् पञ्चाङ्गुलम् चतुर्दश परिणामम् द्वादश दीर्घौ षडङ्गुल विस्तृतौ पदौ त्रिकायत्तावङ्गुष्ठौ अङ्गुष्ठतुल्या प्रदेशिनी तदष्टांशोनाः शेषाः अंगुल चतुर्भागहीनोऽङ्गुष्ठ नखः तदर्ध प्रमाणम् प्रदेशिन्याः तदष्टभागः शेषाणाम् सर्वपादम् अंगुलष्टाङ्गुलोत्सेधः त्र्यङ्गुले पार्श्वी चतुरङ्गुलोच्छायौ इति हंस प्रमाणम् भवति। एतेषां सर्वेषाम् अङ्गानां मानमत्र मया निर्दिष्टं वर्तते अस्मिन् शोधपत्रे। अनन्तरं चित्र प्रतिमायाः भेदाः तो विष्णुधर्मोत्तरे पुराणे प्रतिमानां भेदाः अपि निर्दिष्टाः। चित्रभेदाः सत्यं वैनिकं नागरं मिश्रं चेति भेदेन चित्रं चतुर्विधं भवति। सत्यं चित्रं भवति लोकसदृशं वैनिकं दीर्घाङ्गं सप्रमाणं सुकुमारं चतुरस्रं सुपूर्णं च भवति। नागरं दृढोपचित सर्वाङ्गं भवति। मिश्रं चित्रं पुनः सर्वेषां समासान् निर्मीयते। सत्यं च वैनिकं चैव नागरं मिश्रमेव च चित्रं चतुर्विधं प्रोक्तं तस्य वक्ष्यामि लक्षणम्। यत्किञ्चिल्लोकसदृशं चित्रं तत्सत्यमुच्यते। दीर्घाङ्गे सप्रमाणं च सुकुमारे सुभूमिकं चतुरस्रं सुसम्पूर्णं या दीर्घं नोल्बणाकृतिं प्रमाणं स्थानलम्बाढ्यं वैनिकं तन्निगद्यते। द्विगोपचित सर्वाङ्गं वर्तुलं नद्यनोल्बणं चित्रं तं नागरं ज्ञेयं स्वल्पमाल्य विभूषणं। चित्रमिश्रं समाख्यातं समासान्मनुजेश्वरम्। चित्रगुणाः चित्रस्य स्थानं प्रमाणं भूलम्बः मधुरत्वं विभक्तता सादृश्यं क्षयः वृद्धिश्चेति गुणाष्टकं भवति। चित्रस्य गुणाः स्थान प्रमाणं भूलम्बो मधुरत्वं विभक्तता सादृश्यं क्षयवृद्धि च गुणाष्टकमिदं स्मृतम्। गुणेष्वेतेषु सादृश्यं हि प्रमुखायते। दृष्टं सुसदृशं कार्यं सर्वेषाम् अविशेषतः चित्रे सादृश्यकरणं प्रधानं परिकीर्तितम्। चित्रा इमा निर्दुष्टापि भवितुम् अर्हाः। चित्रदोषाः अतएव निर्दिष्टाः। दौर्बल्यं स्थूलरेखत्वम् अविभक्तत्वं वर्णानां संकरत्वं स्थानहीनं गतरसं शून्यदृष्टिमलीमसं चेतनारहितत्वं चेति
दोषा चित्ते भवन्ति। दौर्बल्यबिन्दुरेकत्वम् अविभक्तत्वमेव च बृहद्दन्तौश्च नेत्रत्वम् अविरुद्धत्वमेव च मानवाकारता चेति चित्रदोषा प्रकीर्तिताः। दौर्बल्यं स्थूलरेखत्वम् अविभक्तत्वमेव च वर्णानां सञ्चरश्चात्र चित्रदोषाः प्रकीर्तिताः। एवमेव स्थानहीनं गतरसं शून्यदृष्टि मलीमसं चेतना रहितं वा स्यात् तदशस्तं प्रकीर्तितम्। चित्रेण लाभाः। किमर्थं चित्रं करणीयम्? सर्वलक्षण संपन्नं चित्तं क्षिप्रं श्रियमावहति, अलक्ष्मीम् अपकर्षति, उत्कण्ठां निर्णेदयति, आगतं शुभं निरुणद्धि, शुभां प्रीतिं प्रथयति, दुःस्वप्न दर्शनं हन्ति, गृहदैवतं प्रीणाति, शून्यत्वं च निवारयति। चित्तमेतत् षडङ्गं भवति। कामसूत्रस्य यशोधरीयायां टीकायां चित्तस्य षडङ्गत्वं लक्षितं। रूपभेदाप्रमाणानि लावण्यं भावयोजनं सादृश्यं वर्णिकाभङ्ग इति चित्रं षडङ्गकम्। चित्रस्य कलान्तर संयोग प्रसिद्ध एव। चित्रसूत्रे चित्रस्य नृत्येन साक्षात् सम्बन्धः प्रतिष्ठापितः। यथा नृत्ये तथा चित्रे त्रैलोक्यानुकृति स्मृता। दृष्टयश्च तथा भावा अंगोपांगानि सर्वशः कराश्च ये महानृत्ये पूर्वोक्त नृपसत्तमा। तैव चित्र विज्ञेया वृत्तं चित्रं परं मतम्। अपराजित पृच्छायां चित्रस्य वैशिष्ट्यं सविस्तरं निरूपितम्। चित्रमूलोद्भवं सर्वं त्रैलोक्यं सचराचरं। चित्रमूलोद्भवं सर्वं जगत्स्थावर जंगमं। सर्वे चित्रोद्भवा वत्स भूधरा द्वीपसागराः पश्यन्ति भावरूपैश्च जले चन्द्रमसं यथा। तद्वच्चित्रमयं सर्वं पश्यन्ति ब्रह्मवादिनः। विश्वं विश्वावतारश्च त्वनादन्तश्च सम्भवेत्। आदिचित्रमयं सर्वं पश्यन्ति ब्रह्मचक्षुषा। देवो देवी शिवः शक्तिः व्याप्तं यतश्चराचरम्। चित्ररूपमिदं ज्ञेयं जीवमध्ये च जीवकं। कूपो जले जलं कूपे विधिपर्याये तस्तथा। तद्वच्चित्रमयं विश्वं चित्रं विश्वे तथैव च। तद्वच्चित्रमयं विश्वं चित्रं विश्वे तथैव च। सम्पूर्णमेव विश्वं चित्रमयमेव वर्तते। भोजराजस्य समरांगण सूत्रधारे चित्रोद्देश लक्षणे चित्रं सर्वशिल्पानां मुखं प्रतिपादितं। चित्रं सर्वशिल्पानां मुखं लोकस्य च प्रियं। निश्चयेन चित्रं कलानां प्रवरं वर्तते। यथोक्तं विष्णुधर्मोत्तरे पुराणे यथा सुमेरु प्लवरो नगानां यथान्दजानां गरुडः प्रधानः। यथा नराणां प्रवरः क्षितीशस्तथा कलानां चेत्रकल्पः। तथा कलानां चेत्रकल्पः। एवं मया चतुष्षष्टिकलासु चित्रकला आलेख्यमिति संक्षेपेण प्रस्तुतं। समयावधि अपि जातः, अतएव तूष्णीं स्थापयामि। अस्तु, बहुत धन्यवादाः आचार्य। सम्यक्तया एव चतुष्षष्टिकलासु कथम् आलेख्यकलायाः वर्णनं विभिन्नक्षेत्रेषु ललिताम्बिकायाः तु नाम कथं चित्रकला मध्ये वर्तते, ततः पद्धति कथं जाता, पुनश्च केषु के कामसूत्रे तृतीय अधिकरणे कथं तस्य प्रस्तावः कृतः, ततः पुनश्च एतेषां कलानां कुत्र कुत्र व्यवहारः सम्पूर्णं जगत् चित्रात्मकमिति कथं वर्तते, एतेषां सर्वेषामेव तत्त्वानि संक्षिप्य आचार्याभिः
प्रस्तुतम एतदर्थं धन्यधन्यः व्यासश्री परिवारो धन्यधन्यः अनेनैव प्रकारेण परवर्तने काले अपि वयं तावत् आचार्याः मुखारविन्दात् किञ्चित् पश्यामः इति सम्पूर्णतया मनसि निधाय तासां चरणकमले नतति समर्प्य अत्रैव वयं विरमामः। इदानीं अस्माकं उपस्थिताः सन्ति प्रायः भारतस्य सर्वेषु राज्येषु तत्र विद्वांसः सन्ति, गवेषकाः सन्ति, पुनश्च विशिष्टाः आचार्याः सन्ति, छात्राः सन्ति। ते सर्वे भवत्याः यत् उपस्थापितं तत् सर्वं गवेषणकार्ये अवश्यमेव संस्थापयिष्यन्ति, अग्रे सारयिष्यन्ति। चित्रषष्टिकलासु चित्रकलायाः यत् महत्त्वं वर्तते, यथा भवद्भिः एव बिन्दुं बिन्दुं पूररीकृत्य सम्पूर्णतया एव उपस्थापितं, तेन सर्वे उपकृताः भविष्यन्ति, नास्ति तु सन्देहस्य अवसरः। भवत्याः चरणकमले दुःखानतिगतिः, भवत्याः पितृचरणानाम् एव चरणकमले अस्माकं महती नति वर्तते, यतोहि वयं तावत् तेषाम् आचार्याणामेव शिष्यतुल्याः। कदाचित् सौभाग्या तेषां मुखारविन्दात् भाषणत्रयं वा अस्माभिः श्रुतम्। अद्य तु भवत्याः मुखारविन्दात् विस्तृतं विस्तृतम्। एतदर्थं पुनश्च भवद्भ्यः धन्यवादं व्याहरामः, ये अत्र धैर्येण इदानीं यावत् संस्कृतकाव्यामृतं संस्कृतशास्त्रामृतं पीतवन्तः, तेभ्यः सर्वेभ्यः वयं तावत् धन्यवादवाक्यं व्याहरामः। इदानीम् अहम् अनुरुन्धे उमाकान्तपण्डा महोदय पङ्क्तिमन्त्रम् उपस्थापयामि। ओम परमात्मने नमः। ओम भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्रः, स्थिरैरङ्गैः सस्तुवांसः तनुभिः व्यसेमहि देवहितं जदायुः। ओम देहो शान्तिः, अन्तरिक्षं शान्तिः, पृथिवी शान्तिः, रापः शान्तिः, ओषधयः शान्तिः, वनस्पतयः शान्तिः, विश्वे देवा शान्तिः, ब्रह्म शान्तिः, सर्वं शान्तिः, शान्तिरेव शान्तिः, सामा शान्तिरेधि। ओम शान्तिः शान्तिः शान्तिः। ओम सर्वेभ्यो नमो नमः। अस्तु, सर्वे अनम्यूट कुर्वन्तु, विश्वकल्याणार्थं प्रार्थनां करिष्यामः। सर्वे भवन्तु जयतु संस्कृतं, जयतु व्यासाय।